ನಮಸ್ಕಾರಗಳು ಕರ್ನಾಟಕ ರಾಜ್ಯ ಜಾನಪದ ಜಾಣರ ವೇದಿಕೆ ಹರಪನಹಳ್ಳಿ ಎಪ್ಪತ್ತನೇ ಕಾರ್ಯಕ್ರಮ ಬುದ್ಧ ಪೂರ್ಣಿಮೆಯ ಪ್ರಯುಕ್ತ ಭಗವಾನ್ ಶ್ರೀ ಬುದ್ಧನನ್ನ ಕುರಿತು ಹಾಡುವುದು ನನ್ನ ಹೆಸರು ರಾಜರಾಮಾಯ್ಕ ಜನತಾ ವಿದ್ಯಾಲಯ ಮಿರ್ಜಾನ್ ಕೊಡ್ಕಣಿ ಪ್ರೌಢಶಾಲಾ ಶಿಕ್ಷಕರು ಕುಮಟ ತಾಲೂಕು ಕಾರವಾರ ಜಿಲ್ಲೆ ಬುದ್ಧ गच्छामि धर्मं शरणं गच्छामि सङ्गं शरणं गच्छामि बुद्धं शरणं गच्छामि रणं गच्छामि सङ्गं शरणं गच्छामि बुद्धं शरणं गच्छामि गौतमबूत नमो नमः गौतमबूत नमो नमः गौतमभूतने नमो नमः गौतमभूतने नमो नमः दुःखद सत्यव कविसिदाता दुःखद सत्यव कविसिदाता नैतिकगुणवनु ತಿಳಿಸಿದಾತ ನೈತಿಕ ಗುಣವನ್ನು ತಿಳಿಸಿದಾತ ಏಕಾಗ್ರತೆ ಮನಸ್ಸಿನಃ ದೋಟಿಯೇನು ಏಕಾಗ್ರತೆ ಮನಸ್ಸಿನಃ ದೋಟಿಯೇನುತ ಲುಂಬಿನಿಯಲ್ಲಿ ಜನಿಸಿದಾತ ಲುಂಬಿನಿಯಲ್ಲಿ ಜನಿಸಿದಾತ ಬೌದ್ಧ ಧರ್ಮದ ಸಂಸ್ಥಾಪಕ ನೀತ बौद्धधर्मद संस्थापकनीता गौतमबुद्धने नमो नमः गौतम बुद्ध ने नमो नमः गौतम बुद्ध ने नमो नमः गौतमबुद्ध ने नमो नमः अधर्म अन्याय पापकृत्य तपमाडदिरि हीनकृत्य अधर्म अन्याय पापकृत्य तपमाडदिरि हीनकृत्य शान्तिमन्त्रदलि तुम्बिदे सत्य शान्तिमन्त्रदलि तुम्बिदे सत्य दुका विपश नद्यान् डुकनिर्वाण विपश्य नद्यान् अष्टाङ्गिकमार्गद तत्त्वज्ञाने अष्टाङ्गिकमार्गद तत्त्वज्ञाने गौतमबुद्धने नमो नमः गौतमबुद्धने नमो नमः गौतमबुद्धने नमो नमः ूतने नमो नमः दुःखद सत्यव कलिषिदाता नैतिक गुणवनु तिडिसिदाता दुःखद सत्यव कलिषिदाता नैतिकगुणवनु तिडिसिदाता गौतमबुद्धने नमो नमः गौतमबुद्ध बोधने नमो नमः गौतमबुद्ध नमो नमः बुद्धं शरणं गच्छामि धर्मं शरणं गच्छामि सङ्गम् शरणं बुद्धं शरणं गच